न्तानाः अहन्तं पुरुषं पशु तं यज्ञं बर्हिषि पुरुषं जाता विग्रता तेन देवस्तथायजन्तः साध्या ऋषयश्च ये ब्रह्मा जिज्ञा सर्वं ब्रह्म सम्पृषदाज्यम् अचाव यदुषं व्यदधु तदिधाम कल्पय मुखम से श्च प्राणायुरजायत नाभ्या आसीदन्तरिक्षम् श्रीष्णोज समवर्तता पद्भ्यां भूमिः सोत्रात् तथा लोकाकम् अकल्पयन् वेदाहमेतं पुरुषम् महान्तम् आदित्य वर्णं तमसु पाले सर्वाणि पुरस्ताख्यमुदाकार तमेवं विद्वानमृत इह भवति नान्यं पन्धा अयनाय विद्यते येज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते ह महिमानः चन्ते यत्र पूर्वे साध्या सन्ति देवाः अध्वस्सम्भोरः पृथिव्यो रसा च विश्वकर्मण समवर्ततानि यस्य विदध्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् विद्वारमृत इह भवति नान्यन्धा विद्यते यणाय प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीरा परिचानन्ति योनि अग्रे तदब्रुवन एस्वैवं ब्राह्मणो विज्ञानं तस्य देवा असंगसे श्रीशते लक्ष्मी च अग्नो अहो रात्रे पास्वे नक्षत्राणि रूपं इष्टं मनीषान अमुं मनीषान सर्वं मनीषान दा य दातुं यज्ञपतये दैः स्वस्मि रसनुनः स्वस्मिर्मानुषेभ्यः ऊर्ध्वं जिवातुजं अस्तु द्विपदेः सं चतुष्पदे ॐ शान्ति